इदानीम् अनुमानस्य स्वार्थपरार्थभेदेन द्वैविध्यम् उच्यते. तच्च अनुमानं स्वार्थपरार्थभेदेनापि द्विविधम् आहुः. यत्र स्वयमेव धूमादिकं दृष्ट्वा व्याप्त्यादिनिरूपणेन अनुमीयते तत् स्वार्थं. व्याप्त्यादिनिरूपणेन इत्युक्ते व्याप्त्यादिज्ञानेन. यत्र स्वयमेव धूमादिकं दृष्ट्वा व्याप्तिज्ञानेन अनुमितिर्भवति तत् स्वार्थानुमानम् इति. यत्र स्वयमेव धूमादिकं दृष्ट्वा व्याप्त्यादिनिरूपणेन अनुमीयते तत् स्वार्थं. यदा पुनः स अर्थः परवाक्येन बोध्यते तदा परार्थमित्याहुस्तयोरेतावती भिदा. स एव अर्थः परवाक्येन बुद्ध्वा यत्र अनुमितिर्भवति तत्र परार्थानुमानम् इति. यदा पुनः स एव अर्थः परवाक्येन बोध्यते तदा परार्थमित्याहुस्तयोरेतावती भिदा. स्वार्थपरार्थयोः एतावदेव भेदः वर्तते इति. एतावानेव भेदः. तत्र परार्थानुमानवाक्यं पञ्चावयवमिति तार्किकाः. परार्थानुमानवाक्यम् इत्येव अस्ति, वाक्यसमूहः इत्याशयेन वाक्यमित्युक्तम् इत्येव वक्तव्यं. परार्थानुमानवाक्यं पञ्चावयवम् इति तार्किकाः. प्रतिज्ञाहेतूदाहरणोपनयनिगमनान्य अवयवाः इति. प्रतिज्ञावाक्यं, हेतुवाक्यम्, उदाहरणवाक्यम्, उपनयवाक्यं, निगमनवाक्यम् इति. यथा क्रमेण उदाहरणम्. अयं पर्वतो अग्निमान् धूमवत्वात् यो यो धूमवान् स स अग्निमान् यथा महानसः धूमवांश्चायं तस्मात् अग्निमान् एव इति. तत्र अयं पर्वतो अग्निमान् इति प्रतिज्ञा, धूमवत्वात् प्रतिज्ञावाक्यं, धूमवत्वादिति हेतुवाक्यं, यो यो धूमवान् स स अग्निमान् यथा महानसः इति उदाहरणवाक्यं, धूमवांश्चायमिति उपनयवाक्यं, तस्मात् अग्निमान् एव इति निगमनवाक्यम्. अत्र परं बोधयितुं पक्षवचनं प्रतिज्ञा पर्वतो अग्निमान् इति. सर्वमपि परं बोधयितुमेव तत् सर्वत्र योजनीयम् इत्येव वक्तव्यं. परं बोधयितुं पक्षवचनं प्रतिज्ञा इत्येव. परं बोधयितुम् इति परोक्षस्थले परार्थानुमानस्थले सर्वत्र अपेक्षते. साधनत्वावदे आवेदकं लिङ्गवचनं हेतुः धूमवत्वादिति. व्याप्तिप्रदर्शनपुरस्सरं दृष्टान्ताभिधानम् उदाहरणं यो यो धूमवान् स स अग्निमान् यथा महानसः इति. सिद्धव्याप्तिकस्य पक्षे उपनयनम् उपनयः इति. धूमवांश्चायम् इति. स हेतुकं पक्षस्य पुनर्वचनं निगमनं तस्मात् अग्निमान् इति. अत्र किमपि वक्तव्यमिति नास्ति. तत्र सिद्धव्याप्तिकस्य इत्युक्ते हेतोः विशेषणं खलु. एवमेवं हेतुमांश्चायम् इत्येव खलु उच्यते. धूमवांश्चायम् इति. तर्हि सः धूमः व्याप्तिविशिष्टः इति. सिद्धव्याप्तिकस्य पक्षे उपनयः. अत्र भ्रूमः प्रतिज्ञया निगमनं हेतुनोपनयस्तथा गदार्थ इति कः कुर्यात् पञ्चावयवघोषणम्. नाम प्रतिज्ञया निगमनवाक्यस्य हेतुवाक्येन उपनयवाक्यस्य च गदार्थता वर्तते इति. इत्युक्ते प्रतिज्ञावाक्ये यदुक्तं तदेव निगमनवाक्येपि उच्यते. हेतुवाक्येन यदुच्यते तदेव उपनयवाक्येन अपि उच्यते इति कृत्वा अन्यतरदेव अपेक्षते. प्रतिज्ञावाक्यं वा निगमनवाक्यं वा अथवा हेतुवाक्यं वा उपनयवाक्यं वा अन्यतरदेव अपेक्षते, उभयमपि नापेक्षते इति. प्रतिज्ञया निगमनं हेतुनोपनयस्तथा गदार्थ इति कः कुर्यात् पञ्चावयवघोषणं तस्मात् त्र्यवयवं ब्रूमः पौनरुक्त्या सह वयम्. उदाहरणपर्यन्तं यद्वा उदाहरणपर्यन्तं वा अथवा उदाहरणादिकं वा इत्युक्ते प्रतिज्ञावाक्यं, हेतुवाक्यम्, उदाहरणवाक्यम् इति त्र्यवयवं वा अथवा उदाहरणवाक्यम्, उपनयवाक्यं, निगमनवाक्यम् इति त्र्यवयवं वा. अत्र सौगतास्तु आहुः तेषां पौनरुक्तं भवति इति. पौनरुक्तं वयं न सहामहे. बौद्धमते किमस्ति, वाक्यद्वयमेव अपेक्षते इत्युच्यते. उदाहरणवाक्यम्, उपनयवाक्यम् एतद्वयमेव अपेक्षते. प्रतिज्ञावाक्यं वा निगमनवाक्यं वा नापेक्षते इत्युच्यते.
साध्यस्य प्राप्तिस्तु अर्थात् भवति इति उच्यते तत्रैव दोषः अध्याहारादेव साध्यस्य प्राप्तिः इत्यत्रैव स एव दोषः इति उच्यते यो यो धूमवान् सः अग्निमान् यथा महानसः धूमवांश्चायम् इत्येतावदुक्तौ तस्माद् अग्निमान् इत्यर्थात् सिद्ध्यति इति सौगताः अतः उदाहरणोपनयौ द्वावेव अवयवौ इति तदपि अयुक्तम् इति तदपि साध्यांशो अध्याहारदोषप्रसङ्गात् साध्यांशे अध्याहारदोषप्रसङ्गात् अपास्तम् साध्यांशस्य अध्याहारः कर्तव्यः स्यात् साध्यस्य अन्यथा इदानीं यो धूमवान् स अग्निमान् यथा महानसः इत्यत्रापि सा नाम तत्र व्याप्तिः अग्नौ व्यापकत्वम् अग्नौ वर्तते इत्युक्तं किन्तु सः अग्निः पर्वते वर्तते इति नोक्तं धूमवान् भवति पर्वतः इत्यपि उक्तम् अग्निमान् भवति इति नोक्तम् इति कृत्वा अग्नेः साध्यस्य अध्याहारः कर्तव्यः स्यात् स एव दोषः इति तस्मात् प्रतिज्ञावाक्यं वा निगमनवाक्यं वा अपेक्षते इति तदेवं पौनरुक्तेन तथा अध्याहारदोषतः तर्कबौद्धमते हित्वा वयं त्र्यवयवे स्थिताः पौनरुक्त्यदोषेण तर्कमतस्य अध्याहारदोषेण बौद्धमतस्य च किं वा दूषणं कृत्वा दूषणं कृत्वा वयं किं स्वीक्रियते नाम प्रतिज्ञा वयं किं स्वीकुर्मः इत्युक्ते त्र्यवयवं इत्युक्ते प्रतिज्ञावाक्यम् उदाहरणपर्यन्तं वा उदाहरणादिकं वा वयं स्वीकुर्मः इति परन्तु आचार्यः इदानीं व्याप्तिः बोधिता तदनन्तरं हेतुसत्त्वं बोधितं तदनन्तरम् अवश्यं श्रोता अवगच्छति खलु तत्र साध्यमस्ति इति तत्र अध्याहारः नापेक्षते खलु अध्याहारं विनापि स्वयमेव अवगच्छति खलु व्याप्तिर्न बोधनीया वा व्याप्तिस्तु बोधिता खलु उदाहरणेन व्याप्तिः बोधिता अस्ति अनन्तरं उदाहरणं नास्ति नोक्तं उदाहरणवाक्यमस्ति यो उदाहरणवाक्यमस्ति खलु महानसः बौद्धमते किं द्वयं वर्तते उदाहरणवाक्यम् उपनयवाक्यम् एवं एतदनन्तरं साक्षात् अनुमितिरेव भवति इति तेषां भवति इति उक्तं तत् सम्यगेव खलु तदा किं साध्यम् अध्याहर्तव्यं स्यात् इति वा न साध्यं नाध्याहर्तव्यं कुतः इत्युक्ते इदानीं व्याप्तिः बोधिता तदनन्तरं हेतुसत्त्वं बोधितं नाम यः कश्चन बुद्धिमान् भवतु सः अवगच्छति खलु तत्र साध्यमस्ति इति तत् पुनः बोधनीयं नास्ति कश्चन मन्दबुद्धिः भवति चेत् तस्य कृते बोधनीयं भवति परन्तु बोधितुं ज्ञातुं शक्यते ऊहितुं शक्यते परन्तु अध्याहारः कर्तव्यः इत्येव किल न अध्याहारः न कर्तव्यः अध्याहारः कुत्र अपेक्षते यत्र श्रोतुः वक्तुः तत्र तात्पर्यं पूर्णं नागतं तस्मिन्नेव स्थले तत्र अध्याहारः कर्तव्यः परन्तु इदानीं नाम वक्तुः किं तात्पर्यमस्ति अन्यस्य अनुमितिः जायताम् इत्यत्रैव तात्पर्यं खलु तस्य तु अनुमितिः जायते एतावति बोधिते सति पक्षसाध्यवान् इति अनुमितिर् जायते वा अवश्यं जायते कुतः न जायते पक्षनिर्देशस्तु कस्मात् लब्धः उपनयात् लब्धो वा एवं अध्याहारस्तु अपेक्षते इत्येव भवति तथापि अध्याहारः इत्युक्ते वाक्यं पूर्णं न भवति वाक्यं पूर्णं न भवति इत्येव वाक्यं निराकाङ्क्षं तिष्ठति नास्ति वा यो यो धूमवान् स वह्निमान् यथा महान् वाक्यं तु पूर्णं जातं खलु यदि इह नाम पूर्णं न तिष्ठति वाक्यं तर्हि अन्यस्य मते अपि पूर्णं न तिष्ठति आयाति खलु तथा वक्तुं न शक्यते बौद्धमते कथं भवति यो यो धूमवान् स वह्निमान् यथा महारसं धूमवांश्चायम्
तस्मात् तथा इति नास्ति नापेक्षते इति उक्तम्। तस्मात् तथा इति स्वयमेव सिद्ध्यति स्वयमेव सिद्ध्यति। परन्तु किम् अनुमीयते किम् अनेन अनुमातव्यम् इति तु सूचितं भवति वा सूचितं भवति। व्याप्तिः दर्शिता खलु, तयैव सूचिता भवति, नाम तयैव सूचितं भवति खलु साध्यम्। यो यो धूमान् गृहवन्यः यथा महानसं तथा च अयं पक्षः निर्दिष्टः। शक्यते भवति उत्तमतया। तत्र किमुक्तं तावदेव साध्यम् अध्यार्तव्यं स्यात् इत्युक्तं तावदेव। तावदेव। द्रष्टव्यं खण्डनम् अन्येभ्यन्तरेण किमपि स्यात् तत्र तार्किकग्रन्थेषु भवति अस्य खण्डनं। तार्किकमते कस्तुगत्य किं भवति पञ्चानाम् अवयवानाम् आकाङ्क्षाक्रमेण अभिधानम् इति अस्ति। तदा प्रतिज्ञाम् आरभ्य निगमनपर्यन्तं किमर्थम् अङ्गीकृतम् इत्युक्ते प्रतिज्ञया अग्रे अग्रे आकाङ्क्षाक्रमेण अग्रिमम् अग्रिमं वाक्यं वक्तव्यमस्ति। आकाङ्क्षाक्रमेण तर्हि आकाङ्क्षा उत्थापनाय प्रथमतः प्रतिज्ञा कर्तव्या, अनन्तरं हेतुप्रतिपादकवाक्यम्, अनन्तरं व्याप्तिप्रतिपादकवाक्यं, दृष्टान्तः, एवं रीत्या क्रमेण गच्छति तत्र अस्ति। परन्तु उक्तरीत्या इदानीम् एकं न्यूनीकृत्य यदा क्रियते तर्हि इतोपि न्यूनीकर्तुं शक्यते इति। तस्मात् तथा तत्तद् निवर्त्य संशयाः वर्तन्ते। तत्तद्वाक्यजन्यबोधेन निवर्त्याः संशयाः भवन्ति। तत् अत्र अवयवग्रन्थे विशिष्य उक्तमस्ति। तद् दृष्ट्वा अस्माभिः किञ्चित् खण्डनम् आलोचयितुं शक्यते। तत्तत् इदं पञ्चानां वाक्यानां किं प्रयोजनमिति प्रकाशिकायां किञ्चित् अस्ति चिन्तयामि। अस्ति तत्र इदमस्ति हेत्वाभासाः नाम हेत्वाभासाः न वर्तन्ते इति सूचयति इति उक्तम्। असत्प्रतिपक्षितत्वादिकम् एवमेवम् अबाधितत्व असत्प्रतिपक्षितत्वादि विशिष्ट साध्यवान् हेतुविशिष्ट साध्यवान् अयम् इति। एवं तथैव एवं शाब्दबोधोऽपि तथैव उक्तः प्रकाशिकायां। तस्मादित्यस्य अर्थः उच्यते। तस्मात् इत्युक्ते हेत्वाभासादिशून्यत्वं सूच्यते इति। तस्मात् पूर्वप्रकृतपरामर्शकत्वं तस्मादित्यस्य अतः तथा उच्यते। परन्तु तद् वक्तुं शक्यते, अत्रापि वक्तुं शक्यते। परन्तु केवलं साध्यम् अध्याहर्तव्यम् इति तु दूषणं पर्याप्तं न स्यात्। भवदुक्तरीत्या साध्यम् अध्याहर्तव्यम् इति तु दूषणं पर्याप्तं नास्ति इति चिन्तयामः। इदं सर्वं सूचनीयं चेत् अपेक्षते खलु। किन्तु अस्य सूचनम् अपेक्षते इत्युच्यते चेत् अत्र निगमनवाक्यमेव अपेक्षते इति वक्तव्यं खलु। प्रतिज्ञावाक्येन निगमनवाक्यस्य गतार्थत्वं तु तथा वक्तुं न शक्यते तदा सति। न न न पक्षप्रदर्शनम् अपेक्षते। पक्षप्रदर्शनं निगमनेन न क्रियते खलु। तस्मात् तथा इत्यनेन इदानीम् अत्र अस्माभिः किमुक्तं प्रतिज्ञावाक्येन निगमनवाक्यं गदार्थम् इति, अथवा निगमनवाक्येन प्रतिज्ञावाक्यमिति। तर्हि प्रतिज्ञावाक्ये साध्यस्य तथा निर्देशः नास्ति खलु अबाधितत्व असत्प्रतिपक्षितत्वविशिष्टत्वेन। नास्ति नास्ति अत एव पौनरुक्तं नास्ति तार्किकैः उच्यते। एवम् अत्र तु तर्हि तथा खण्डनं कर्तुं न शक्यते खलु इति। साध्यस्य निर्देशाभावः अस्ति इत्येव वक्तुं शक्यते। परन्तु आचार्यः तदपि अन्यथा वक्तुं शक्यते खलु। इदानीं साध्ये अबाधितत्वादिकं भासते इत्यपेक्षते चेत् निगमनम् अपेक्षते किन्तु तथा अपेक्षते इति अस्माभिः वक्तुं न शक्यते। अस्माभिः इत्युक्ते मीमांसकैः वक्तुं न शक्यते खलु इति। एवं कुतः इत्युक्ते इदानीं निगमनवाक्यस्य प्रतिज्ञावाक्येन गदार्थत्वम् उच्यते खलु। गदार्थत्वम् उक्तम्। तर्हि यदि प्रतिज्ञावाक्येपि साध्यस्य तथा
बोधः स्यात् इत्युक्ते किम् अबाधितत्व सत्यं सत्यम् असत्प्रतिपक्षितत्वविशिष्टत्वेन पुनश्च आचार्यः पुनः नाम अपेक्षते चेत् नाम इदमपि निगम वक्तुं शक्यते गतार्थत्वं यदा उच्यते तदानीं समानार्थकत्वं स्वीकृत्य एव गतार्थत्वं वक्तव्यम्। एवमेवमेवम् एवं परन्तु इदानीम् एतदपि वक्तुं शक्यते आचार्यः इदानीम् अनुमितिकरण प्रतिबन्धकाः ये हेत्वाभासाः तन् नाम ते न वर्तन्ते इति तत्र उदाहरणवाक्येनैव सूचितमिति वक्तुं शक्यते खलु कथञ्चित् अनुमितिप्रतिबन्धकाश्चेत् अतएव अनुमितिप्रतिबन्धकः अनुमितिप्रतिबन्धकस्थले तत्र कश्चन क्लेशः अस्ति अङ्गीकरोमि अबाधितत्व असत्प्रतिपक्षितत्वादिकम् इत्युक्ते अन्यत् करणप्रतिबन्धकानां मास्तु अनुमितिप्रतिबन्धकाः सत्प्रतिपक्ष बाधादयः एवं तेन सन्ति इति इदानीं निगमनवाक्येन सूच्यते इति तदपि वक्तुं शक्यते खलु इदानीं तत्र हेतुः एतादृशः वर्तते इत्यनेनैव सूचयितुं शक्यते खलु नाम प्रतिहेतुः नास्ति इत्यादिकं वक्तुं शक्यते खलु तेनैव कथं भवति हस्तिरस्ति इत्युक्तं तावदेव प्रतिहेतुर्नास्ति इति कथं लभ्यते तदपि इदानीं लभ्यते इति न तत् विवक्षितमिति लभ्यते तावदेव एवम् अतो इदानीम् एतावता तस्मात् तथा इति कथनेन सर्वं लभ्यते वा न लभ्यते लभ्यते इत्युक्ते तद् नास्ति इति सूच्यते नास्ति इति विवक्षा तावदेव एवं विवक्षा वर्तते इति अनुमानं पञ्चावयवाक्यानि यः वदति तस्य तादृशी विवक्षा अस्ति विवक्षा पश्चात् उपपादनीया अन्य कथं नास्ति कथं बाधो नास्ति कथं सत्प्रतिपक्षो नास्ति पश्चात् वक्तव्यमेव विवक्षा सूच्यते इत्येव प्रज्ञानं तत्र किञ्चित् द्रष्टव्यं ग्रन्थेषु अज्ञायते ग्रन्थेषु द्रष्टव्यम् बौद्धमतस्य विशिष्य खण्डनं यदा भवति तदानीं द्रष्टुं शक्यते कः क्लेशः इत्युक्ते एतादृशविषये तार्किकाश्चेत् सम्यक् विशिष्य तदर्थं बहु निरूपयन्ति इदानीं तूष्णीं न त्यजन्ति एकैकं वाक्यम् अपेक्षते एव इति तु तत्र निष्कृष्टं लिखन्ति आलोच्य लिखन्ति अत्र तु नापेक्षते इत्युक्त्वा एकेन वाक्येन खण्डनं कृत्वा मीमांसकः ग्रन्थेषु अपि प्राचीनग्रन्थेषु अपि पश्यामश्चेत् एवं रीत्या साध्यम् अध्यार्थव्यं स्यात् सामान्यम् एकं दूषणम् उक्त्वा अग्रे अग्रे गच्छन्ति अतः विशिष्य तत् परीक्षां न कुर्वन्ति इति क्लेशः अतः अस्तु पश्यामः तर्हि तदेवं पौनरुक्त्येन तथाध्याहारदोषतः तर्कबौद्धमते हित्वा वयं त्र्यवयवे स्थिताः तत्र उदाहरणान्तं यथा पर्वतो अग्निमान् धूमवत्वाद् यो धूमवान् सः अग्निमान् यथा महानसः इति उदाहरणाधिकं यथा यो धूमवान् सः अग्निमान् यथा महानसः धूमवांश्च अयं तस्माद् अग्निमान् इति अत्र धूमवांश्च अयम् इत्यनेन पक्षनिर्देशकृतः इति वक्तव्यम् अथवा अग्निमान् इत्यत्र पक्षनिर्देशकृतः इति वा अयम् इत्यनेनैव पक्षनिर्देशकृतः एवम् एवम् इदानीं हेत्वाभास आरम्भः अथ प्रतिज्ञाहेतोश्च दृष्टान्तस्य च दूषणं क्रमेण कथ्यते अस्माभिर्यद्वेद्यं वादिनां पुरः अत्र कः विशेषः हेतोरेव दोषः इति नोच्यते प्रतिज्ञादोषः हेतोर्दोषः दृष्टान्तस्य दोषः हेतुदोषः प्रतिज्ञादोषः दृष्टान्तदोषः इति त्रिधा दोषस्य विभागः क्रियते अथ प्रतिज्ञाहेतोश्च दृष्टान्तस्य च दूषणं क्रमेण कथ्यते अस्माभिर्यद्वेद्यं वादिनां पुरः तत्र प्रतिज्ञादोषः इत्यत्रैव किं बाधः सत्प्रतिपक्षः इत्यादिकम् आगच्छति तत्र सत्प्रतिपक्षस्य विषये नोच्यते बाधितस्य विषये बाधविषये उच्यते तत्र परप्रतिपादनार्थं पक्षवचनं हि प्रतिज्ञा जिज्ञासितधर्मविशिष्टस्य पक्षः इत्युक्तम् अत्र किं सन्दिग्धसाध्यवान् इति नोक्तं जिज्ञासितसाध्यवान् पक्षः इत्युक्तं तत्रैव इदानीं जिज्ञासितसाध्यांशे एव अत्र दोषः उच्यते इत्युक्ते जिज्ञासितसाध्यस्य निश्चयः अस्ति चेत् सिद्धविशेषणरूपदोषः निश्चयः तत्
जिज्ञासितसाध्यस्य पक्षे पूर्वमेव निश्चयः वर्तते चेत् नाम सिद्धसाधनमिति सिद्धसाधनम् एवं सिद्धसाधनमित्येव इत्येव तदेव सिद्धविशेषणं सिद्धविशेषणम् एवं सिद्धविशेषणत्वं नाम पक्षस्य विशेषणं किल साध्यम् एवम् एवं तदेव तर्हि पक्षे साध्यं सिद्धमित्यर्थः एवम् अथवा तद्विपरीतस्य निश्चयः वर्तते चेत् जिज्ञासितसाध्यस्य अभावः निश्चितश्चेत् बाधितविशेषणं विशेषणः भवति पक्षः तथा च सिद्धविशेषणत्वं बाधितविशेषणत्वम् इत्यादिकं पक्षस्य दोषः पक्षस्य दोषः अथवा प्रतिज्ञादोषः इति एवं किं प्रसिद्धिर् किं तत् प्रसिद्धिर्नास्ति चेत् साध्यस्य प्रसिद्धिर्नास्ति चेत् विशेषणस्य जिज्ञासितधर्मरूपविशेषणस्य प्रसिद्धिर्नास्ति चेत् अप्रसिद्धविशेषणः इति पक्षस्य दोषः प्रतिज्ञादोषः इति वा तदेव उच्यते जिज्ञासितधर्मविशिष्टस्य पक्षः इत्युक्तं ततश्च तद्रूपपरिच्छेदात् तद्विपरीतपरिच्छेदात् वा अन्यत्र अप्रसिद्धत्वाद् वा यः न जिज्ञासितः धर्मः तद्विशिष्टस्य च न पक्षत्वम् इति सिद्धविशेषणः बाधितविशेषणः अप्रसिद्धविशेषणस्य पक्षाभासः एव इति तदावेदकं वचनमपि प्रतिज्ञाभासः एव तद्रूपपरिच्छेदात् इत्युक्ते निश्चयात् तद्विपरीतपरिच्छेदात् साध्याभावनिश्चयात् अन्यत्र अप्रसिद्धत्वात् साध्य अप्रसिद्ध्या वा यः न जिज्ञासितः धर्मः साध्यं तर्हि तद्विशिष्टस्य न पक्षत्वं तादृशसाध्यविशिष्टस्य पक्षत्वं नास्ति तत्र क्रमेण सिद्धविशेषणः भवति बाधितविशेषणः भवति अप्रसिद्धविशेषणः भवति पक्षाभास एव इति तदावेदकं वचनमपि प्रतिज्ञाभास एव तद्यथा क्रमेण उदाहरणं किं सिद्धविशेषणः पक्षः यत्र भवति नाम सिद्धविशेषणरूपपक्षाभासः प्रतिज्ञाभासः यत्र कुत्र भवति इत्युक्ते वह्निरुष्णः इति सिद्धविशेषणः उष्णत्वं सिद्धमस्ति इति कृत्वा सिद्धविशेषणः इति पूर्वमेव निश्चितमिति वह्निरुष्णः इति सिद्धविशेषणः यत् कुत्रचित् तथा अनुमीयते चेत् तत्र सिद्धविशेषणत्वरूपदोषः वर्तते इति वह्निरनुष्णः इति बाधितविशेषणः वह्नेरनुष्णत्वं कुत्रचित् साध्यते चेत् तत्र किं बाधितविशेषणत्वरूपदोषः क्षित्यादिकं सर्वज्ञकर्तृकम् इति अप्रसिद्धविशेषणः सर्वज्ञकर्तृकत्वं कुत्रापि न प्रसिद्धं घटादिषु वा कुत्रापि न प्रसिद्धमिति कृत्वा इदम् अप्रसिद्धविशेषणः अयं पक्षः आचार्यः वस्तुतः आश्रयसिद्धिरपि हैव तस्य संग्रहः कर्तव्यः खलु तस्याः आश्रयसिद्धेः सङ्ग्रहः कर्तव्यः इति वा कर्तव्यः एवम् आश्रयसिद्धेरपि हैव संग्रहः कर्तव्यः खलु इति पक्षदोषत्वेन वा एवं नाम प्रतिज्ञादोषत्वेन तस्याः अपि संग्रहः अपेक्षते कर्तव्यः आम् नास्ति वा नास्ति तस्य नास्ति एवं साध्या प्रसिद्धिः उक्ता आश्रयसिद्धिः नोक्ता आश्रयसिद्धिः तर्हि कुत्र आगच्छति अग्रे अस्ति वा अग्रे नास्ति इत्येव भवति आश्रयसिद्धिः अस्ति खलु अत्र शास्त्रदीपिकायाम् आश्रयसिद्धिः उक्ता एव अत्र आश्रयसिद्धिः अपि अस्ति पक्षाप्रसिद्धिः आश्रयसिद्धिः द्वेधा उभयम् अत्र न निरूपितमस्ति उभयम् पक्षाप्रसिद्धिः आश्रयप्रसिद्धिः अनयोः कः भेदः न ज्ञायते तत्र पक्षतावच्छेदकाभाववत् पक्षः आश्रयसिद्धिः एवं पक्षाप्रसिद्धिः किं भवति गगनारविन्दं सुरभि इति तर्कसङ्ग्रहे प्रसिद्धम् उदाहरणमस्ति किल एवं तत्र अरविन्दं पक्षः अरविन्दे गगनीयत्वम् अप्रसिद्धम् इति किल वक्तव्यम् तदानीं पक्षस्य अप्रसिद्धिर्नास्ति पक्षस्तु अरविन्दं तत्तु प्रसिद्धं तस्य विशेषणमेव अप्रसिद्धम् इति कृत्वा
पक्षतावच्छेदकं नास्ति इत्येव पक्षतावच्छेदकाभावात् पक्षः इति आश्रयासिद्धिरेव यत्र तु विशेष्यमेव अप्रसिद्धं तदानीं पक्षाप्रसिद्धिः किन्तु अरविन्दत्वं पक्षतावच्छेदकं न भवति वा अरविन्दत्वं पक्षतावच्छेदकं भवति तर्हि गजनीयत्वमपि पक्षतावच्छेदकं भवति किल इति हा किञ्चित् पक्षतावच्छेदकं प्रसिद्धं चेदपि पक्षतावच्छेदकान्तरम् अप्रसिद्धम् पक्षतावच्छेदकत्वेन यद्यद् विवक्षितं तत्सर्वं प्रसिद्धं भवेत् किल अन्यथा आश्रयासिद्धिः इति यदा विशेष्यमेव अप्रसिद्धम् एवमेवमेव पक्षतावच्छेदकं प्रसिद्धं किन्तु पक्षस्य अप्रसिद्धिर्वर्तते इति तत्र पक्षाप्रसिद्धिः एवम् उभयमपि अप्रसिद्धं चेदपि वा विशेषणं विशेष्यं द्वयमपि अप्रसिद्धं चेदपि न विशेषणम् अप्रसिद्धं चेत् आश्रयासिद्धिरेव भवति खलु विशेष्यं प्रसिद्धं विशेषणम् अप्रसिद्धं चेत् आश्रयासिद्धिः इदानीं विशेषणं अपि न प्रसिद्धं विशेष्यमपि न प्रसिद्धं चेत् तत्र विशेषणाप्रसिद्धिः आश्रयासिद्धिरेव भवति नास्ति वा भवतु नाम इदं नाम किं किं दोषसङ्करेपि तद् न्यायः अस्ति खलु दुष्टसङ्करेपि दुष्टसङ्करेपि दोषः सङ्करः एवं तन्न पृष्टम् इदानीं विशेषणम् अप्रसिद्धं चेत् आश्रयासिद्धिः इत्येव वक्तुं शक्यते खलु भवतु किमपि भवतु तत्र तात्पर्यमिदमेव तत्र उभयं भवति इति वक्तव्यं खलु यत्र उभयम् अप्रसिद्धं तत्र उभयं भवति तावदेव खलु अस्तु उभयं भवति तावत् एवम् आचार्य इदानीं तत्र इदमुक्तं खलु पक्षाप्रसिद्धिः इति तत्र किम् उदाहरणं वक्तुं शक्यते उदाहरणं वा किमपि आलोचनीयं किमपि तथा प्रसिद्धं नोच्यते कुत्रापि सर्वत्र कश्चित् विशेष्यांशः प्रसिद्धः कर्तुं शक्यते इति वर्तते अतः पक्षाप्रसिद्धिः इति विशिष्य नास्ति इति वदन्ति एवं नैयायिकैः विशिष्य तत् स्वीकर्तुमेव न शक्यते इत्येव वक्तव्यं खलु नैयायिकरीत्या स्वीकर्तुं न शक्यते वेदान्तिरीत्या स्वीकर्तुं शक्यते इत्येव वक्तव्यम् यतोहि एवं तुच्छं पक्षीकृत्य यत्र यतः पश्यतु शशशृङ्गम् इत्युच्यतां किमन्यतां तत्र शृङ्गं प्रसिद्धं शशीयत्वम् अप्रसिद्धं सर्वत्रैवमेव परन्तु तत्रापि एवं तत्रापि आश्रयसिद्धिरेव निरूपयितुं शक्यते आश्रयसिद्धिरेव आश्रयसिद्धिरेव अतः किं कर्तव्यं यस्मिन् मते शशशृङ्गम् इति अखण्डपदार्थः अस्ति वेदान्तरीत्या तथैव खलु व्यवहारः शशीयत्वविशिष्टं शृङ्गं शशशृङ्गम् इति न शशशृङ्गम् इति किञ्चित् शब्दज्ञानानुपाति वस्तुशून्यः इति पदार्थः उच्यते योगमतरीत्या अद्वैतमतरीत्या वेदान्तमतरीत्या तदानीं तद् विशेष्यं क्रियते चेत् तत्र पक्षाप्रसिद्धिः इति वक्तुं शक्यते अस्तु तर्हि किं साध्याप्रसिद्धिः इदानीम् आश्रयासिद्धिरेव न निरूपिता इति वा अस्मिन् ग्रन्थे एवं नास्ति आश्रयासिद्धिरेव नास्ति एतावता न दृष्टम् अग्रे अस्ति वा इति न ज्ञायते पश्यामः अस्ति चेत् इदानीं प्रतिज्ञादोषत्वेन नोक्तमस्ति अग्रे अन्यथा उच्यते वा इति न ज्ञायते उच्यते चेत् प्रतिज्ञादोषत्वेनैव वक्तव्यं खलु एवं तदेव तथा नोक्तमस्ति प्रतिज्ञादोषत्वेन नोक्तमस्ति न कुतः इत्युक्ते इदानीम् अग्रे वाक्यद्वये पक्षस्य प्रवेशः एव नास्ति दृष्टान्तवाक्ये वा हेतुवाक्ये वा पक्षस्य प्रवेशः एव नास्ति अतः निरूपणीयं चेत् इहैव निरूपणीयं भवति एवमेव कुतः त्यक्तम् इति न ज्ञायते शास्त्रदीपिकायामस्ति आश्रयासिद्धिरुक्ता किं किम् अन्ये के दोषाः उक्ताः प्रतिज्ञादोषत्वेन वा प्रतिज्ञादोषत्वेन एतत् तृतीयमस्ति एवम् अग्रे व्याख्यातः एवं सोक्तिबाधनं लोकविरुद्धता इत्यादिकम् उच्यते
तर्हि कुत्रचित् अन्तर्भावो भवति वा इति पश्यामः। कदाचित् किं भवति संज्ञान्तरेण वदन्ति। तथापि न भवति इत्येव भाति। एतावत्पर्यन्तं किम् उक्तं? साध्या प्रसिद्धिरुक्ता, एवं सिद्धसाधनमुक्तं, सिद्धसाधनमुक्तं, बाधः बाधः उक्तः। उक्तः। इतोपि पश्यामः, कदाचित् शब्दान्तरेण उच्येत। पश्यामः। इदानीं किं सिद्धविशेषणस्य एवं बाधितविशेषणस्य च उदाहरणम् उक्तम्। एवम् इदानीम् अप्रसिद्धविशेषणस्य उदाहरणं क्षित्यादिकं सर्वज्ञकर्तृकम् इति अप्रसिद्धविशेषणः। घटादिषु क्वचिदपि सर्वज्ञकर्तृकत्वस्य असिद्धत्वात् सर्वज्ञकर्तृकत्वं कुत्रापि न प्रसिद्धम् इति कृत्वा क्षित्यादिकं सर्वज्ञकर्तृकम् इति प्रतिज्ञाभास एव। इदानीं तत्रापि बाधितविशेषणः इत्यत्र बाधकप्रमाणभेदेन तत्र बाधितविशेषणस्थले भेदः वर्तते। बाधकप्रमाणभेदेन बाधितविशेषणत्वावान्तरविशेषः द्रष्टव्यः। तत्र वह्निर् अनुष्णः इति प्रत्यक्षभातः पूर्वम् उक्तः। वह्निरनुष्णः इति बाधितविशेषणस्य उदाहरणम् उक्तं। तत्र वह्नेरनुष्णत्वं नास्ति, उष्णत्वमेव वर्तते इति प्रत्यक्षेण निश्चितम् इति कृत्वा अत्र प्रत्यक्षबाधः वर्तते। अनुमानस्यापि यदा प्रबलत्वं स्पष्टं भवति तदा अनुमानबाधः। यदा मन इन्द्रियं न भवति अभूतात्मकत्वात् दिगादिवत् इति अनुमानं। तत्र मन इन्द्रियं न इति प्रतिज्ञावाक्यम् अस्य प्रतिज्ञाभासत्वं वर्तते इत्युच्यते। कुतः इत्युक्ते मनसः इन्द्रियत्वं पूर्वमेव अनुमानेन निश्चितमिति। कथं मनसः सिद्धिर्कथं भवति इत्युक्ते सिद्धिः कथं भवति इत्युक्ते कथं धर्मिग्राहकमानेन सिद्धिर्भवति। तर्हि तादृश अनुमानेन मन इति पदार्थस्य सिद्ध्यनन्तरमेव मनसः इन्द्रियत्वम् अस्ति वा नास्ति वा इति अनुमातुं शक्यते। तर्हि मनः धर्मिग्राहकमानेन इत्युक्ते प्रकृत अनुमाने मनः इति पक्षः। एवं पक्षीकर्तुं तर्हि पक्षः अत्र पक्ष एव धर्मी। एवं तर्हि पक्षस्य ग्राहकं किञ्चित् प्रमाणं प्रदर्श्यैव अनन्तरमेव मनः इति पक्षीकर्तुं शक्यते। इति कृत्वा मनसः ग्राहकं यत् प्रमाणम् उच्यते तत् प्रमाणं किं करोति इत्युक्ते इन्द्रियत्वेन रूपेण एव मनसः साधनं करोति। एवम् इति कृत्वा उपजीव्यविरोधः स्यात् इत्येव आशयः। उपजीव्यविरोधस्य उपजीव्यविरोधः इति कथम् इत्युक्ते अनुमाने पक्षनिर्देशं विना अनुमानं न भवति। अनुमाने अवश्यम् अपेक्षितः यः पक्षः तस्य निर्देशाय मनसः इन्द्रियत्वम् अपेक्षते। यथा इन्द्रियत्वेन रूपेण एव तत् सिद्ध्यति। तथा वा आचार्यः, नाम द्रव्यत्वेन रूपेणापि मनसः सिद्धिः शक्यते खलु? न शक्यते। कथं शक्यते? न ज्ञायते, नाम न शक्यते। तथा अस्ति वा इति? इन्द्रियत्वेन मनः इति कश्चित् पदार्थः अस्ति इति किमर्थं वक्तव्यं? किञ्चित् द्रव्यमस्ति इति। द्रव्यमित्युक्ते एवं द्रव्यम् इति सिद्ध्यति। तद् द्रव्यत्वं पश्चात् सिद्ध्यति। द्रव्यं वा गुणो वा इति वस्तुगत्या साक्षात् द्रव्यत्वेन न सिद्ध्यति। तत् सः पदार्थः सङ्कल्पविकल्पादि अथवा सुखादिसाक्षात्कारं प्रति करणत्वेनैव सिद्ध्यति। सुखादिसाक्षात्कारः किञ्चित् करणकः इत्येव सिद्ध्यति। करणत्वेन सिद्धस्य तस्य अनन्तरं द्रव्यत्वं वा गुणत्वं वा इति तु पश्चात् अनुमानेन परीक्षणीयम्। सम्यक्। अनुमानस्यापि यदा प्रबलत्वं स्पष्टं भवति तदा अनुमानबाधः। यथा मन इन्द्रियं न भवति अभूतात्मकत्वात् दिगादिवत् इति। अत्र इन्द्रियत्वेन मनसः अनुमीयमानत्वात् ग्राहकेणैव अनुमानेन तस्य अनिन्द्रियत्वं बाधितम् इति। एवं शीघ्रभाविनाम् अनुमानानां सर्वत्र बाधकत्वं द्रष्टव्यं। शीघ्रभाविनाम् इत्युक्ते उपजीव्य अनुमानानाम् इत्येव आशयः। बाधकत्वं द्रष्टव्यं। शाब्दबोधो यथा नाम शाब्दबाधो यथा
शाब्देन बाधा भवति कुत्र यागादयः स्वर्गसाधनं न भवन्ति क्रियात्वात् गमनवत् इति अनुमानं तत्र यागादयः स्वर्गसाधनं न इति प्रतिज्ञावाक्यम् अस्य प्रतिज्ञाभासत्वं वर्तते इत्युच्यते अत्र स्वर्गकामो यजेत इति वाक्येनैव किं यागस्य स्वर्गसाधनत्वं सिद्धमस्ति इति तद्वाक्येन अस्य तद्वाक्येन इति वा तद्वाक्यार्थबोधेन अस्य प्रतिज्ञायाः आभासत्वम् अस्याः प्रतिज्ञायाः आभासत्वम् अत्र स्वर्गकामो यजेत इत्यादि वाक्यैः यागादेः स्वर्गसाधनत्वबोधनात् तदभावः शाब्दबाधितः यथा वा स्पृश्यं नरास्थि प्राण्यङ्गत्वात् शङ्खवत् इति अनुमानं तत्र स्पृश्यं नरास्थि इति किं प्रतिज्ञावाक्यं तत्र तस्य स्पृश्यं स्पर्शयोग्यम् एवं स्पर्शयोग्यम् इति अनुमीयते तत्र स्पृश्यं नरास्थि इति प्रतिज्ञावाक्यस्य आभासत्वं वर्तते नारं स्पृष्ट्वा तु सस्नेहं सचेलं जलमाविशेदिति वाक्येन अथवा वाक्यार्थबोधेन अस्य प्रतिज्ञाभासत्वं वर्तते इति बाधितत्वात् एवं गौः गवे सदृशो न भवति प्राणित्वात् पुरुषवद् इत्यत्र उपमानबाधः गौः गवे सदृशो न इति प्रतिज्ञाभासः तत्र उपमित्य इति वक्तव्यं बाधा भवति देवदत्तो बहिर्नास्ति तत्र अदृश्यमानत्वात् इति यत्र अनुमीयते तत्र देवदत्तो बहिर्नास्ति इति प्रतिज्ञाभासत्वं वर्तते अर्थापत्या बहिर्भावस्य साध्यमानत्वात् इति गृहेपि नास्ति बहिरपि नास्ति इति न बहिर्वर्तते इति किम् अर्थापत्या निश्चीयते इति जीवित्वात् रूपवान् वायुः द्रव्यत्वात् पृथिवीवत् इत्यत्र अनुपलम्भबाधः वायुः रूपवान् इति प्रतिज्ञा तस्य अनुपलब्धिप्रमाणेन बाधः वर्तते अन्येपि प्रतिज्ञादोषाः सन्ति यावज्जीवमहं मौनी इत्युक्तौ हि स्वोक्तिबाधनं यावज्जीवमहं मौनी इत्युक्तौ इति यावज्जीवमहं मौनी भवामि इति उच्यते चेत् तत्र स्वोक्तिबाधनरूप किं स्ववचनविरोधः इति दोषः भवति नेन्दुश्चन्द्रगिरा वाच्यः इति लोकविरुद्धता इन्दुः चन्द्रशब्दस्य वाच्यो न भवति इत्युच्यते चेत् लोकविरुद्धता इति दोषः शब्दादेः प्रागनित्यत्वम् उक्तं येनैव तेन तु नित्यत्वे पुनरुक्ते स्यात् पूर्वसञ्जल्पबाधनम् पूर्वं शब्दादेः अनित्यत्वम् उक्तम् अनन्तरं शब्दादेः नित्यत्वम् उच्यते चेत् स्ववचनविरोधः एव भवति किन्तु अत्र पूर्वसञ्जल्पबाधनमिति उक्तमस्ति अनयोः भेदः वर्तते वा इति न ज्ञायते नाम तस्मिन्नेव वाक्ये विरोधः प्रतीयते इति स्वोक्तिबाधनस्थले वस्तुतः इदं निगमन इदं खलु प्रतिज्ञान्तरं खलु इदम् एवम् एवम् इति एवम् अत्र एतावदेव अस्ति एतावता प्रतिज्ञाभासः समाप्तः इदानीं हेत्वाभासः तत् श्वः अस्ति